उत्प्रेक्षायाम् आस्म खलु। उत्प्रेक्षा संभावना स्याद् उत्प्रेक्षा वस्तु हेतु फलात्मना। एतत् अस्माभिः विवृतमासीत्। वस्तुरूपेण हेतुरूपेण फलरूपेण वा आत्मशब्दस्य अर्थः स्वरूपं वस्तुस्वरूपेण अथवा फलरूपेण अथवा कारणरूपेण उत्प्रेक्षणं संभावनम् उत्प्रेक्षा भवति। तस्य स्पष्टमर्थमपि दीक्षितः दर्शितवान्। अन्यधर्मसम्बन्धनिमित्तेन अन्यस्य अन्यतादात्म्यसंभावनम् उत्प्रेक्षा। अन्यस्य शब्दस्य अर्थः कस्यचित् इति स्वीकरणीयः। अन्यस्य कस्यचित् पदार्थस्य अन्यधर्मसम्बन्धनिमित्तेन कस्यचित् पदार्थसम्बन्धरूप निमित्तम् अस्ति इति कारणेन अन्यसादृश्य तत्सादृश्य संभावना तत्सादृश्य तत्तादात्म्य संभावना तद अभेद संभावना। अर्थात स्थाणुः अस्ति, स्थाणुः दण्डायमानत्वादि दर्शनेन एव स्थाणुं पुरुषं मन्ये इति कथयति चेत् स्थाणौ पुरुषधर्मसम्बन्धः दृष्टः। अन्यस्य अर्थात् स्थाणोः अन्यधर्मसम्बन्धनिमित्तेन पुरुषधर्मसम्बन्ध कारणात् पुरुषतादात्म्यसंभावना पुरुषाभेदस्य ऊहः। स्थाणुः पुरुषः इति मन्ये तथैव भवति खलु। अभेद संभावना भवति तत्तादात्म्य संभावनम् उत्प्रेक्षा। एतावत्पर्यन्तम् अस्माभिः दृष्टमासीत्। सा च वस्तुफलात्मता गोचरत्वेन त्रिविधा। वस्तुरूपेण हेतुरूपेण फलरूपेण च त्रिधा दृश्यते इति कारणात् त्रिविधा। अत्र वस्तुनः कस्यचित् वस्तुअन्तरतादात्म्य संभावना प्रथमा स्वरूपोत्प्रेक्षा। यत्किंचित् वस्तु भवति, यः कश्चन पदार्थः भवति, तस्य अन्यपदार्थरूपेण संभावना वस्तूत्प्रेक्षा अथवा स्वरूपोत्प्रेक्षा इत्यपि उच्यते। तथापि व्यवहारः प्राचीनैः कृतः अस्ति। वस्तूत्प्रेक्षा अथवा स्वरूपोत्प्रेक्षा। अत्र वस्तुनः कस्यचित् वस्तुअन्तरतादात्म्य संभावना अन्य वस्तु अभेद संभावनम् प्रथमा स्वरूपोत्प्रेक्षा। द्वितीया हेतुत्प्रेक्षा वस्तु हेतु फलात्मना। द्वितीया हेतुत्प्रेक्षा भवति अहेतोः यद् हेतुः न तस्य हेतुरूपेण संभावना। वस्तुतः अस्माकम् औष्ण्यस्य दूरीकरणार्थमेव वृष्टिः संजाता इति मन्ये। अस्माकं औष्ण्यं जातम् अस्मासु करुणया इव मेघः वृष्टिं कृतवान्। अस्मासु मेघस्य करुणा नास्ति। मेघस्य सहज कार्यमेव वृष्टिः। किन्तु वृष्टिसम्भवः यः अस्ति सः स्वाभाविकः, पुनः भिन्नकारणकः। वृष्टौ भिन्नं भिन्नं कारणमस्ति। तत् कारणं सर्वम् अपसार्य किं क्रियते अस्माभिः? अस्मासु करुणया इव मेघः वृष्टिं कृतवान्। करुणारूपकार्यं तत्र संभाव्यते, उत्प्रेक्ष्यते। करुणा न हेतु वृष्टेः। वस्तुस्थितौ वृष्टेः कारणं करुणा न भवति, तथापि तथा उच्यते। अहेतोः यत् कारणं नास्ति तस्य
कारणत्वेन संभावनम हेतुत्प्रेक्षा। यत् फलं नास्ति तत् फलत्वेन संभावनम फलोत्प्रेक्षा। वस्तुतः तस्य तत् फलं न, ओरिजिनल यदस्ति तत् त्यक्त्वा अन्यत् फलम् ऊह्यते। अफलस्य फलत्वेन संभावनम फलोत्प्रेक्षा। तदेव उक्तम् अहेतोः हेतुभावेन अफलस्य फलत्वेन उत्प्रेक्षा। अहेतोः हेतुत्वेन अफलस्य फलत्वेन उत्प्रेक्षा। हेतुत्प्रेक्षा फलोत्प्रेक्षा इति उच्यते। तत्र आद्या स्वरूपोत्प्रेक्षा उक्त विषया अनुक्त विषया चेति द्विधा। तत्र आद्या प्रथमा स्वरूपोत्प्रेक्षा। सा उक्त विषया अनुक्त विषया चेति द्विधा। एतत् पूर्वं प्रथम वर्गे मया प्रदर्शितं सर्वम्। तत्र वस्तुत्प्रेक्षायाम् उक्त विषया अनुक्त विषया चेति द्वैविध्यं भवति। पुनः हेतुत्प्रेक्षा फलोत्प्रेक्षा इति पुनः यत् प्रकारद्वयमस्ति तत्र सिद्ध विषया असिद्ध विषया इति भेदद्वयं भवति। आहत्य षट्प्रकाराः भवन्ति। प्रथमवर्गे एव अस्माभिः चार्ट् निर्मितमासीत्, तदेव तेन विवृतम्, अन्यत् किमपि नास्ति। इदानीम् अस्माभिः उदाहरणवाक्यं द्रष्टव्यम्। धूमस्तोमं तमश्शङ्के कोकी विरह सुष्मणा। कश्चन कविः अंधकारं वर्णयति। एतत् वस्तुतः सत्यम्, अंधकारस्य एव वर्णनम्। धूमस्तोमः धूमराशिः, स्तोमः नाम समूहः, राशिः। धूमस्तोमः अयं तमः न धूमस्तोमं तमश्शङ्के कोकी विरह सुष्मणा। अंधकारस्य वर्णनमत्र प्रकृतमस्ति। तमः नाम अंधकारः। अंधकारः धूमस्तोम धूमराशिः। कस्य धूमस्य राशिः? कोकी विरह सुष्मणा। कोकपक्षिण्याः चक्रवाकपक्षिण्याः विरह सुष्मा, विरहाग्निः। सुष्मन् शब्दस्य अर्थः अग्निः। कोक पक्षिण्याः विरहरूप अग्नेः धूमराशि इति मन्ये। शङ्के, शङ्के शब्दः अपि उत्प्रेक्षावाचकः अस्ति। मन्ये शङ्के ध्रुवं प्रायः नूनमित्येवमादयः उत्प्रेक्षावाचकशब्दाः। इव शब्दोऽपि तादृशः एवमुक्तमस्ति। कोकपक्षी दंपत्योः विरहः संभवति अंधकारे। प्रियतमः कुत्र अस्ति इति प्रियतमया न ज्ञायते, प्रियतमा कुत्र अस्ति इति प्रियतमेन न ज्ञायते, अंधकारे। कोकपक्षिणो वस्तुतः दंपती एव स्तः सर्वदा एव, किन्तु अंधकारे तेषां विघटनं भवति। विघटने जाते सति किं भवति? विरहः भवति परस्परं। विरहः संतापजनकः इति कारणात् अग्निः, विरहाग्निः, विरहज्वाला इत्यादि वर्णनं कविसमये अस्ति। विरहः अग्निः, अग्निः अस्ति चेत् किं स्यात्? धूमः भवेत् इत्यर्थः।
अग्निः ज्वलति चेत् तार्किकाः अत्र विवदन्ते यत्र यत्र अग्निः तत्र तत्र धूमः इति तु नास्ति। तार्किकाः विवदन्ते तप्तायः पिण्डे लक्षणसमन्वयः न भवति। तो यत्र यत्र धूमः तत्र तत्र वह्निः। किन्तु वयमपि तार्किकविरुद्धाः न स्मः। किमर्थम्? अस्माभिः अन्धकारः धूमत्वेन कल्पितः। अन्धकारः धूमत्वेन कल्पितः चेत् धूमोत्पत्तौ वह्निः कल्पनीयः। विरहः एव अग्निः इत्युक्तम्। अतएव कोकपक्षिण्याः विरहाग्निः यः अस्ति तज्जन्यः धूमस्तोमः अयम् अन्धकारः इति शङ्के। निश्चयं न कृतवान् अयं कवि। निश्चयः चेत् किं भवति? रूपकं भवति। अभेदः निश्चितश्चेत् रूपकम्, संभावितश्चेत् उत्प्रेक्ष। अभेदस्य संभावनम् उत्प्रेक्ष, अभेदस्य निश्चयः रूपकम्। न तथा न। धूमस्तोमं तमश्शङ्के कोटिविरह सुष्मणा। काव्यलिङ्गालङ्कारः कथं भवति? कोकपक्षिणोः विरहजन्य विरहाग्नीनां विरहसुष्मणां विरहाग्नीनां धूमराशिः इति मन्ये। यत्र भवता किं चिन्त्यते इति इदानीं मया ज्ञातं। यत्र कारणविवक्षा भवति तर्हि काव्यलिङ्गालङ्कारः स्यात्। सा युक्तियुक्तता सर्वत्र स्यात्। कान्त्या स्मरवधूयन्ति इत्यस्ति। स्मरभार्यावत् आचरति कान्त्या इत्युक्तम्। तत्रापि तथा स्यात् खलु इदानीं। काव्यलिङ्गालङ्कारः न भवति। कोकी विरह सुष्मणां कोकपक्षी रूपकालङ्कारः अस्ति। विरहाग्निः इत्यस्ति खलु, तत्र रूपकमस्ति। रूपकालङ्कारमिश्रणेन भवति। अस्माकं तत्र न तात्पर्यम् उत्प्रेक्षादस्ति तावदेव गृह्यते। कोकपक्षी अग्नीनां धूमराशिः इति इमम् अन्धकारं मन्ये। द्वितीयवाक्यं किम् अस्ति? अस्य अर्थं दीक्षितैव विवृणोति अग्रे। स्थूलतः अर्थज्ञानं भवति इति कारणात् मया अर्थः उच्यते। सम्यक् विवृतवान् दीक्षितः। लिम्पतीव तमोऽङ्गानि वर्षतीवाञ्जनं मनवा। तमः अंधकारः अंगानि लिम्पति इव। अर्थात् अंगानि लिम्पति नाम एवं स्टिक् भवति। अंगानि लिम्पति इव अंधकारः। अंधकारे कश्चन गच्छति। वस्तुतः मृच्छकटिकस्य पद्यमेव। तत्र वसन्तसेन अंधकारे गच्छति। अंधकार कार्य गच्छति तदा लिम्पति इव तमोऽङ्गानि इति वर्णः। अंगानि लिम्पति इव अंधकारः। अंगस्य लेपनं करोति इव। नभः आकाशः अंजनं वर्षति इव। अंजनं नाम कज्जलं। कज्जलं वर्षति इव।
अंधकारस्य वर्णनं क्रियमाणमस्ति वस्तुतः। अंधकारं दृष्ट्वा कथयति अयमन्धकारः मम अंगानि लिम्पति इव दृश्यते। पुनः नभः आकाशः अंजनं कज्जलं वर्षति। रक्तौ तवांघ्री मृदुलौ भुवि विक्षेपणात् ध्रुवम्। ध्रुवं नाम प्रायः, नूनम्, आल्मोस्ट। भुवि विक्षेपणात्, भुवि एवं किमुच्यते, भुवि विक्षेपणं नाम क्षेपणं, स्थापनं, प्लेसमेंट। भुवि विक्षेपणात्, भूमौ स्थापनात्, भूस्पर्शात् इत्यर्थः। तव अंघ्री मृदुलौ ध्रुवं। ध्रुवं प्रायः तव चरणौ मृदुलौ कोमलौ। यत्किंचित् कठोरं वस्तु वयं पुनः पुनः एवं एवं कुर्मश्चेत् किं भवति, स्मूत् भवति खलु। स्मूत् भवेदेव अवश्यं। पुनः पुनः इदानीं नारिकेलफलं दृश्यते, फलं स्वीकृत्य सम्यक् ताडनं चेत् किं भवति, लूस् भवति खलु, स्मूत् भवति खलु। तदेव कथयति। न न न, अत्र मृदुलौ इति न विवक्षा, रक्तौ। मृदुलौ तव चरणौ, कोमलौ तव पादौ, भुवि विक्षेपणात्, भुवि पुनः पुनः एवं स्थापनादेव रक्तौ, शोणितौ, रक्तवर्णयुक्तौ जातौ। सहजतया एव रक्तवर्णौ वस्तुतः, किन्तु तत्र भिन्नकारणं सः कल्पयति। भुवि विक्षेपणात् रक्तौ प्रायः। त्वन्मुखावेच्छया नूनं पद्मैर्वैरायते शशि। चंद्रोदये सति पद्मानि संकुचन्ति इति कविसमयः अस्ति। अर्थात् पद्मानि संकोचयति चंद्रः। पद्मानि सह बंद करो, ऑफ करो। किमर्थं? सः पद्मानां शत्रुत्वं स्वीकृतवान् चन्द्रः त्वन्मुखावेच्छया। तव मुखस्य कान्तिं प्राप्तुं, कान्तिम् इच्छन् चन्द्रः पद्मैः वैरायते। अर्थात् कस्याश्चित् सुन्दर्याः मुखं यदस्ति तत् मुखं पद्मैः साकं शत्रुत्वं करोति। पद्मैः साकं सर्वदा फैटिंग करोति सौन्दर्यस्पर्धायां। चन्द्रः किं चिन्तितवान्, स्पर्धायाम् अहं यदि भागं गृह्णामि तर्हि मम पराजयः निश्चितः। तस्मात् मया तर्हि किं कर्तव्यं, मुखसुन्दर्याः, मुखस्य शत्रवः ये सन्ति तैः साकं फैटिंग कर्तव्यं। तदा किं भवति, सुन्दर्याः हास्येन साकं फ्रेंडशिप् भवति। शत्रोः शत्रुः आत्मीयः, शत्रोः शत्रुः आत्मीयः। चन्द्रः किं चिन्तितः, सौन्दर्यस्पर्धायां सुन्दरी मुखस्य कमलानां च स्पर्धा, माती स्पर्धा, कमलानामेव सर्वदा पराजयः, प्रतिवर्षं तथैव। चन्द्रः भागं न गृहीतवान्, अथापि किञ्चित् स्थानं सम्पादनीयं लोके, तर्हि किं कर्तव्यं, सुन्दरी मुखेन साकं मैत्री सम्पादनीया। मैत्रीं सम्पादयतु इति वक्तुं न इच्छति, स्वयमेव किं करोति, पद्मैः साकं वैरं करोति, शत्रुत्वं करोति। तेन अस्याः फ्रेंडशिप् लभ्यते। नूनं प्रायः एवं इति उत्प्रेक्षा। नूनम् इति उत्प्रेक्षावाचकः शब्दः। त्वन्मुखावेच्छया नूनं पद्मैर्वैरायते शशि। पद्मैः वैरायते नाम
वैरम् आचरति, शत्रुत्वं करोति, मध्यः किं कुचयोर्धृत्यै बद्धः कनकदामभिः। एवं वा इति शंका। अत्र किं शब्दस्य शंकार्थः। सुन्दर्याः मध्यभागः कटिभागः यः अस्ति सः कनकदामभिः बद्धः। कनकदाम यदस्ति, कनकदाम नाम तत्र काञ्ची इत्युच्यते। काञ्ची नाम अत्र रशना इत्यपि उच्यते। रशना बेल्ट्, एकं बेल्ट्। तस्य सुन्दर्याः कटिभागे बेल्ट् अस्ति, सुवर्णस्य बेल्ट् अस्ति। सुन्दर्याः मध्यः कटिभागः कनकदामभिः, कनकरज्जुभिः बद्धः। किं कुचयोः धृत्यै, स्तनयोः धारणार्थं किम्। तो हि सुन्दर्याः कटिप्रदेशः अस्ति अत्यन्तं लघु, सिंहकटि, किन्तु स्तनौ महान्तौ, उपरि यौ स्तनौ स्तः महान्तौ, तयोः धारणं केन कर्तव्यम्। मध्यभागः प्रायः वेट् धारणं करोति किल सर्वत्र। सुन्दर्याः कटी एव बहु लघ्वी अस्ति, कथं वेट् धारणं करोति। तस्मात् किं कृतं, बेल्ट् स्थापितं किम् इति शङ्का प्रकटिता। मध्यः किं कुचयोर्धृत्यै बद्धः कनकदामभिः। कनकदामस्य बन्धने यत् फलं नास्ति तद् भिन्नं फलं प्रेक्षितं। कुचयोः धृत्यै, कुचयोः धारणार्थम् इति फलं, तदर्थं शङ्का प्रकटिता, उत्प्रेक्षा एव। प्रायोज्यं त्वत्पदेनैक्यं प्राप्तुं तोये तपस्यति। सुन्दरीं प्रति कविः उक्तवान्, अब्जं यदस्ति कमलं तत् तोये नाम जले तपस्यति, तपश्चरणं करोति। तपश्चरणं करोति। प्रायोज्यं त्वत्पदेन ऐक्यं प्राप्तुं तोये तपस्यति। त्वत्पदेन, तव पदेन अर्थात चरणेन साकम् ऐक्यं प्राप्तुम्, एकत्वं लब्धुम्, अर्थात तत्रैव लयं प्राप्तुम्, लीनं भवितुम्, लयं प्राप्तुं तोये तपस्यति। सायुज्यमोक्षः इत्युच्यते। सायुज्यमोक्षः नाम तद्रूपेण एव तत्र लयः। नदी यथा समुद्रं प्रविश्य समुद्ररूपेण एव तिष्ठति, एवं सामान्यतः दर्शनशास्त्रे उच्यते यः जीवः भवति सः मोक्षलाभे सति परमात्मरूपेण एव तिष्ठति, तत्र लीनो भूत्वा तद्रूपेण एव तिष्ठति। इदानीं पद्मं किं चिन्तयति, मम मोक्षः नाम परमात्ममोक्षः न, सुन्दर्याः पादः अस्ति तद्रूपेण मम आकृतिः आवश्यकी अस्ति, तत्र मम लयः आवश्यकः। पादरूपेण अवस्थानं मम इष्टमस्ति, तस्मात् जले तपस्यां करोति। जपं कुर्वन्ति खलु जले कण्ठपर्यन्तं स्थित्वा तपश्चरणं कुर्वन्ति। पद्ममपि तथैव दृश्यते खलु, कण्ठः दृश्यते उपरि एव, सर्वदा एवं तिष्ठति जले। किमर्थं तथा तपस्यति, तपश्चरणं करोति। किमर्थं तपः, तव सुन्दर्याः पादेन साकम् ऐक्यं प्राप्तुम्, अर्थात् तव पादरूपेण स्थातुमिच्छति। कमलं कमलत्वं न इच्छति, इदानीं सुन्दरी पादत्वम् इच्छति, तस्मात् तपश्चरणं। संभावना स्यादुत्प्रेक्षा इत्यस्य एवं श्लोकानाम् अर्थः अस्ति। दीक्षितः विवरणं कृतवान्,
येषां षण्णामप्युत्प्रेक्षाणां धूमस्तोमम् इत्यादीनि क्रमेणोदाहरणानि। षट् उत्प्रेक्षाः याः अत्र उक्ताः सन्ति तेषां धूमस्तोम इत्यादीनि क्रमेण उदाहरणानि क्रमशः। रजनीमुखे सर्वत्र विसृत्वरस्य तमसः नैल्यदृष्टिप्रतिरोधकत्वादि धर्मसम्बन्धेन गम्यमानेन निमित्तेन सद्यः प्रियविघटित सर्वदेशस्थित कोकाङ्गना हृदुपगत प्रज्वलिष्यद्विरहानलधूमस्तोम तादात्म्यसंभावना स्वरूपोत्प्रेक्षा तमसः विषयस्य उपादानात् उक्तविषया। तमो व्यापनस्य नभःप्रभृति भूपर्यन्त सकल वस्तु सांद्र मलिनीकरणेन निमित्तेन तमःकर्तृक लेपन तादात्म्योत्प्रेक्षा नभःकर्तृक अंजन वर्षण तादात्म्योत्प्रेक्षा च अनुक्त विषया स्वरूपोत्प्रेक्षा उभयत्रापि विषय भूत इति स्यात्। तमो व्यापनस्य अनुपानः। अत्र किञ्चित् चिन्तनीयमस्ति। धूमस्तोमं तमश्शङ्के कोकी विरहसुष्मणाम् इति वाक्यमस्ति। अत्र अन्धकारस्य वर्णनं क्रियते। किं कथयति इत्र? रजनीमुखे अर्थात रात्रिकालारंभे, रजनी नाम रात्रिः, मुखं नाम प्रारम्भः। रजनीमुखे रात्रिकालारंभे सर्वत्र देशे सर्वस्थानेषु विसृत्वरस्य अर्थात प्रसृतस्य व्याप्तस्य, विसृत्वर नाम प्रसारशीलः अंधकारः, विसृत्वरस्य प्रसारशीलस्य तमसः अंधकारस्य नैल्य दृष्टिप्रतिरोधकत्वादि धर्म संबंधेन गम्यमानेन निमित्तेन एकमेव अंगीकरोति पद। अत्र तमः विषयः वस्तु, तमः धूमराशिः इति उत्प्रेक्षितः। तमः धूमराशि अभेदस्य उत्प्रेक्षणम्। ऊहः तमः धूमराशिः। लक्षणवाक्ये किमस्ति? अन्यस्य अन्यधर्मसम्बन्धनिमित्तेन अन्यतादात्म्यसंभावनम् उत्प्रेक्षा। अन्यस्य नाम तमसः, विषयस्य इत्यर्थः। अन्यधर्मसम्बन्धनिमित्तेन धूमराशिधर्मः, धूमराशिधर्माः के? दीक्षितेन उक्तं नैल्यं। नैल्यं नाम नीलवर्णः। धूमः अपि नीलवर्णात्मकः, अंधकारः अपि तादृशः। दृष्टिप्रतिरोधकत्वम्, दर्शन सामर्थ्यं यदस्ति अस्माकं तत् प्रतिरोधकत्वं, बन्धकत्वम्। अंधकारेऽप्यस्ति, धूमेऽप्यस्ति। धूमः व्याप्तः अस्ति चेत् अग्रे किम् अस्ति इति न ज्ञायते। महान् धूमः अस्ति चेत् पुरस्तात् किम् अस्ति इति न ज्ञायते। दृष्टिप्रतिरोधकत्वं धूमेऽप्यस्ति। नैल्यम् उभयत्र अस्ति धर्मः एव। एवम् अस्य धर्मसम्बन्धः अत्रापि दृश्यते इदानीं। तेन निमित्तेन किं करोति? एतस्य तादात्म्यम् अभेदं तमसि कल्पयति। तदा तमः धूमराशिः
इति मन्ये। अन्यधर्म सम्बन्धं विना किमपि कल्पयितुं न शक्यम्। अन्धकारः अमृतम् इति मन्ये। अवगच्छतु। कः सम्बन्धः? धूमराशि इति मन्ये साधु भवति। क्षीरं शिला इति मन्ये। भवान् भूलोके नास्ति, भूलोके नास्ति। उत्प्रेक्षायां सम्बन्धः अन्यधर्मसम्बन्धः वर्तते। अस्य यः धर्मः अस्ति सः धर्मः नैल्यं दृष्टिप्रतिरोधकत्वम् इत्यादि अत्रापि तथैव अस्ति। तस्मात् अयमन्धकारः धूमराशिः इति मन्ये। सम्यक् उक्तं खलु? अर्थात् अंधकाररूपः विषयः धूमराशिरूप विषयांतर तादात्म्येन उत्प्रेक्षितः। तादात्म्यं नाम अभेदः। अभेदेन एव उत्प्रेक्षा वर्तते। वस्तुत्प्रेक्षा, वस्तु अत्र तमः। यत्किञ्चित् वस्तु वस्त्वन्तर रूपेण धूमराशि रूपेण उत्प्रेक्ष्यते। दीक्षितेन उक्तं तमः अंधकारः यः अस्ति तस्य नैल्यदृष्टिप्रतिरोधकत्वादिधर्मसम्बन्धः अस्ति। नैल्यं दृष्टिप्रतिरोधकत्वम् इति पृथक् स्वीकरणीयम्। इत्यादि धर्मसम्बन्धः अस्ति। सः धर्मः गम्यः। गम्यः नाम अभिव्यङ्ग्यः, शब्दतः उक्तः नास्ति। मुखं चन्द्रं मन्ये इत्यत्र आह्लादकत्वादि धर्मः गम्यः, व्यङ्ग्यः। तथैव खलु मुखं चन्द्रः। सादृश्यं दृष्ट्वा एव तथा उक्तं मुखं चन्द्रः इति, किन्तु धर्मः व्यङ्ग्यः। सादृश्योत्पादक धर्मः व्यङ्ग्यः। अर्थात् वस्तुतः एवं दीक्षितेन उक्तं तदपेक्षया अन्यनिष्ठ साधारण धर्म कारणेन इति उच्यते चेत् साधारण धर्म कारणेन कस्यचित् पदार्थस्य अन्य पदार्थरूपेण संभावना। एवं वक्तव्ये अन्य धर्म इति सामान्यतः अन्य धर्म नाम अन्य साधारण धर्म इत्यर्थः। साधारण धर्म एव गम्यमानं तदेव निमित्तं कारणमत्र। उत्प्रेक्षणे कारणं तदेव। तत्र किमपि दृष्टं शिला अस्ति वस्तुतः, किन्तु भूतः किमर्थं? शिलायाः भूतसाम्यं तत्र संभावनायां कारणं, सादृश्यं कारणं। तस्मात् निमित्तं तदेव। तेन निमित्तेन गम्यमानेन सादृश्यरूप निमित्तेन सद्यः प्रिय विघटित सर्वदेशस्थित कोकांगना हृदुपगत प्रज्वलिष्यद्विरहानल धूमस्तोमतादात्म्य संभावना। दीर्घ शब्द विन्यासः कृतः, किमपि नास्ति। सद्यः नाम तत्क्षणे एव प्रिय विघटित, प्रियतमात् विप्रयुक्तः कोकपक्षिणी विघटित सर्वदेशस्थित कोकांगना। सर्वदेशस्थित तादृश्यः पक्षिणः सर्वत्र सन्ति। तत्र काप्यस्ति, तत्र कापि, तत्र कापि, तत्र काप्यस्ति एव। प्रियतमात् विघटिताः बह्व्यः कोकपक्षिण्यः सर्वदेशस्थः तत्र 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 इति। तादृश कोकांगना, कोक महिला अर्थात कोकपक्षिणी स्त्री, कोकांगना। कोकांगना अंगना नाम महिला। कोकांगना हृदुपगत हृदये स्थित प्रज्वलिष्यद्विरहानल। इदानीं नेक्स्ट अत्यन्तं प्रज्वलिष्यति।
अग्नेः प्रज्वलनात् पूर्वं किं भवति? धूमोद्भवः। इदानीं धूमोद्भवावस्था अग्रे प्रज्वलिष्यत्, अग्रिमकाले ज्वलिष्यत्। विरह अनल, विरह रूप अग्नि, तस्य धूमः, अनल धूम स्तोम, धूम राशि, स्तोमो नाम राशि, तद् राशि तादात्म्य उत्प्रेक्षा, राशि अभेदेन उत्प्रेक्षा। दीक्षितैः सुव्यवस्थितवाक्यरचना, अस्माकं प्रथमं क्लेशः एव किमपि नास्ति। प्रियतमात् विघटिताः बह्व्यः कोकपक्षिण्यः याः सन्ति, तेषां हृदये किञ्चित् कालानन्तरमिदं विरहाग्निः यः प्रज्वलिष्यति 10 निमेषानन्तरम्, इदानीं न ज्वलितः, किञ्चित् उत्पद्यमानः अस्ति, तत्काले किं भवति? धूमः उत्पद्यते। अग्नेः प्रथमं काष्ठादिषु तथैव दृश्यते खलु, धूमः प्रथमम्। अस्मात् प्रज्वलिष्यत् अग्रे। विरहानल, विरहाग्नि रूप न, विरह रूप अग्नेः धूमस्तोम, धूमराशि, तत् तादात्म्य संभावना स्वरूपोत्प्रेक्षा, वस्तुत्प्रेक्षा इत्यर्थः। अत्र तमसः विषयस्य उपादानात् उक्त विषया, विषयः तमः, अंधकारः अत्र वर्णनीयः अस्ति खलु, तस्य शब्दतः ग्रहणात् अत्र उक्तविषया स्वरूपोत्प्रेक्षा। विषयः शब्दतः उक्तः अस्ति, किन्तु अग्रिमोदाहरणे उक्तः नास्ति। यतोहि अंधकारं दृष्ट्वा कविः कथयति लिम्पतीव तमोऽङ्गानि वर्षति वाञ्जनं नभः, तद् नेक्स्ट्।